నమః శివాయ. స్త్రీ రుద్రంలోని నమ్మకం ఇది కేవలం మంత్రాల సమాహారం కాదు. మనలోని అహంకారాన్ని కరిగించి శివతత్వాన్ని మేల్కొలిపే వేదనాదం. చాలామంది ఈ మంత్రాలను భక్తితో వింటారు. కానీ అర్థం తెలిసిన క్షణం ప్రతి పదం ఒక శక్తిగా మారుతుంది. ప్రతి శబ్దం ఒక అనుభూతిగా మారుతుంది. ఈ వీడియోలో సిద్ధగురు పవిత్ర స్వరంలో ఆలపించబడిన శుక్ల యజుర్వేద నమ్మకం 66 మంత్రాలు వాటి నిగూఢ అర్థాలతో కలిసి మీకు భక్తితో సమర్పిస్తున్నాము. అర్థాన్ని గ్రహిస్తూ వినండి. మీరు కేవలం శ్రోతలు కాదు, ఆ దివ్య శక్తిని అనుభవించే ధ్యాన సాధకులు. మనసును ప్రశాంతంగా ఉంచండి. శ్వాసను నెమ్మదిగా తీసుకోండి. భక్తితో ఈ ఆత్మానుభవ యాత్రను ప్రారంభించండి. रुद्राय अथ जगद्गुरु स्वरसहित परिष्कर्ता चतुर्वेद ज्ञान ब्रह्मा सिद्धगुरु श्री रमणानंद महर्षि पठिता शुक्ल यजुर्वेदीया षट्षष्टि नमक मंत्र पठनम्। गणानां त्वा गणपतिं हवामहे प्रियाणां त्वा प्रियपतिं हवामहे निधीनां त्वा निधिपतिं हवामहे वसो मम आहमजानि गर्भधम त्वमजासि गर्भधम्। नमस्ते रुद्रमन्यवभूतोत इषवे नमः बाहुभ्यामुदते नमः या ते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तन्वा शन्तमया गिरिशन्ताभिचाकसीः यामि शृङ्गिरिसन्तहस्ते बिभर्ष्यस्तवे शिवां गिरित्रतां कुरु माहि गुंसेः पुरुषं जगत् शिवेन वचसा त्वा गिरिशाच्छावदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असत् अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिषक् अहीगुंश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यो धराजीः परासुव असौ यस्ताम्रो अरुणा उत बभ्रुः सुमङ्गलः ये चैनगुं रुद्रा अभितो दिक्षु श्रिताः सहस्रशो वैशागुं हेडयीमहे असौव्यो वसर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नदृशन्नुदहार्यः सदृष्टो मृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे आतो ये अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्त्वमुभयो राज्ञोर्जां याश्च ते हस्त इषवः पराता भगवो वप
विज्यन्धनुः कपर्दिनो विशल्यो बाणवागुं उत अनेशन्नस्य या इषव आभुरस्य निषङ्गदिः याते हेतिर्मीडुष्टमहस्ते बभूवते धनुः तयास्मान् विस्पतस्त्वम यक्ष्मया परिभुजा ॐ नमो भगवते रुद्राय परिते धन्वनो हेतिरस्मान् पृणक्तु विश्वतः अथो या इषुधिस्तवारे अस्मन्निधेहितम् अवतत्य धनुष्ट्वगुं सहस्राक्षशते शुधे निशीर्य शल्यानामुखा शिवो नः सुमना भव नमस्त आयुधायानातताय धृष्णवे उभाभ्यामुत ते नमो बाहुभ्यां तव धन्वने मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमानवुक्षितं मानो वधीः पितरं मोत मातरं मानः रियास्तन्वो रुद्ररीरिषः मानस्तोके तनये मान आयुषे मानो घोषु मानो अश्वेषु रीरिषः मानो वीरान् रुद्रभामिनो वधीर्हविष्मन्तः सदमित्वा हवामहे नमो हिरण्यबाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः शस्पिञ्जराय द्विषीमते पथीनां पतये नमो नमो हरिकेशायोपवीतिने उष्टानां पतये नमः नमो बभ्रुषाय व्याधिने नानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तथायिने क्षेत्राणां पतये नमो नमः सूताय हन्त्यै वनानां पतये नमः नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृताय औषधीनां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमः उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमः नमः कृष्णाय तया धावते सत्त्वनां पतये नमो नमः सहमानाय निव्याधिना आव्याधिनीनां पतये नमो नमो निषङ्गिने ककुभाय स्तेनानां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमः नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निषङ्गिण इषुधिमते तस्कराणां पतये नमो नमः श्रुकायिभ्यो जिघागुं सद्भ्यो मुष्णतां पतये नमो नमो श्रीमद्भ्यो नक्तं चरद्भ्यो विकृन्तानां पतये नमः
नम उष्णीषिणे गिरिचराय कुलुञ्चानां पतये नमो नमः येषुमद्भ्यो धन्वायिभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्योऽस्यद्भ्यश्च वो नमः ॐ नमो भगवते रुद्राय नमो विसृजद्भ्यो विद्यद्भ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः शयानेभ्य आसीनेभ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमः नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो स्वेभ्यो स्वपतिभ्यश्च वो नमो नमः आव्याधिनीभ्यो विविद्यन्तेभ्यश्च वो नमो नमः उगणाभ्यस्तृगुंहतीभ्यश्च वो नमः नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमः नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमो रथिभ्यो अरथेभ्यश्च वो नमो नमः शत्रुभ्यः संगृहीतृभ्यश्च वो नमो नमो महद्भ्यो अर्भकेभ्यश्च वो नमः नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमो निषादेभ्यः पुञ्जिष्ठेभ्यश्च वो नमो नमः स्वनिभ्यो मृगयुभ्यश्च वो नमः नमः स्वभ्यः स्वपतिभ्यश्च वो नमो नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च सिपिविष्टाय च नमो मीढुष्टमाय चेषुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च सवृधे च नमो ग्र्याय च प्रथमाय च नम आशवे चाजिराय च नमः शीघ्राय च शीभ्याय च नम ऊर्म्याय चावस्वन्याय च नमो नादेयाय च वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय चापरजाय च नमो मध्यमाय चापगल्भाय च नमो जघन्याय च बुध्न्याय च नमः शोभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः श्लोक्याय चावसान्याय च नमः उर्वर्याय च खल्याय च ॐ नमो भगवते रुद्राय
नमो वन्याय च कक्ष्याय च नमः स्रवाय च प्रतिस्रवाय च नमः आसुषेनाय चासुरथाय च नमः शूराय चावभेदिने च नमो बिल्मिने च कवचिने च नमो वर्मिणे च वरुधिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय चाहनन्याय च नमो धृष्णवे च प्रमृषाय च नमो निषङ्गिणे चेषुधिमते च नमः तीक्ष्णेशवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः कुल्याय च सरस्याय च नमो नादेयाय च पैशन्ताय च नमः कूप्याय च वट्याय च नमो विद्याय च तप्याय च नमो मेध्याय च विद्युत्याय च नमो वर्ष्याय च वर्ष्याय च नमो वाक्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः शङ्गवे च पशुपतये च नम उग्राय च भीमाय च नमोऽग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवाय च मयो भवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमस्तीर्थ्याय च कूल्याय च नमः शस्प्याय च हीन्याय च नमः सिकत्याय च प्रवाह्याय च नमः किगुंसिलाय च शयनाय च नमः कपर्दिने च पुलस्तये च नमः हिरण्याय च प्रपच्याय च नमो व्रज्याय च गोष्ठ्याय च नमस्तल्प्याय च गेह्याय च नमो हृदयाय च निवेश्याय च नमः काठ्याय च गह्वरेष्ठाय च ॐ नमो भगवते रुद्राय नमः शुष्क्याय च हरित्याय च नमः पागुं सौव्याय च रजस्याय च नमो लोप्याय चोलप्याय च नमः ऊर्व्याय च सूर्याय च नमः पर्णाय च पर्णशदाय च नमः उद्गुरमाणाय चाभिघ्नते च नमः आखिदते च प्रखिदते च नमः ईशुकृद्भ्यो धनुष्कृद्भ्यश्च वो नमो नमो वः किरिकेभ्यो देवानागुं हृदयेभ्यो नमो विचिन्वत्केभ्यो नमो विक्षिणत्केभ्यो नमः आनिर्हतेभ्यः
द्रावे अन्धसस्पति दरिद्रनीललोहित आसां प्रजानामीशां पशूनां मा भेर्मा रोङ्मोचनः किञ्चन ममत् इमा रुद्राय तवसे कपर्दिने क्षयद्वीराय प्रभरामहे मतिः यथा शमसद्विपदे चतुष्पदे विश्वम् पुष्टं ग्रामे अस्मिन्ननातुरम् या ते रुद्रशिवा तनोः शिवा विस्वाहा भेषजि शिवा ऋतस्य भेषजि तया नो मृडजीवसे परिणो रुद्रस्य हेतिर्पृणक्त् परित्वेषस्य दुन्मति रघायोः अवस्थिरा मघवद्यस्तनुष्व मीड्भस्तोकायतनयाय मृड मीडुष्टम शिवतम शिवो नः सुमना भव परमे वृक्ष आयुधं निधाय कृत्तिं वसान आचर पिनाकं बिभ्रदागहि विकिरिद्रविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुं हेतयोऽयमस्मन्निवपन्तु ताः सहस्राणि सहस्रशो बाहोस्तव हेतयः तासामीशानो भगवः पराचीनामुखाकृधि असंख्याता सहस्राणि ये रुद्रा अधिभूम्यां तेषागुं सहस्रयोजने वा धन्वानि तन्मसि अस्मिन् महत्यन्नवेन्तरिक्षे हवा अधि तेषागुं सहस्रयोजने वा धन्वानि तन्मसि ॐ नमो भगवते रुद्राय नीलग्रीवाः शिथिकण्ठादिवगुं रुद्रा उपश्रिताः तेषागुं सहस्रयोजने वा धन्वानि तन्मसि नीलग्रीवाः शिथिकण्ठाः शर्वा अधः क्षमाचराः तेषागुं सहस्रयोजने वा धन्वानि तन्मसि ये वृक्षेषु शिस्पिञ्जर नीलग्रीवा विलोहिताः तेषागुं सहस्रयोजने वा धन्वानि तन्मसि ये भूतानामधिपतयो विशिखासः कपर्दिनः तेषागुं सहस्रयोजने वा धन्वानि तन्मसि ये पथां पतिरक्षय ऐलवृदा आयुर्युधः तेषागुं सहस्रयोजने वा धन्वानि तन्मसि ये तीर्थानि प्रचरन्ति शुकाहस्ता निषङ्गिणः तेषागुं सहस्रयोजने वा धन्वानि तन्मसि येनेषु विविध्यन्ति पात्रेषु पिबतो जनान् तेषागुं सहस्रयोजने वा धन्वानि तन्मसि य एतावन्तश्च भूयागुं सश्च दिशो रुद्रा पितस्थिरे तेषागुं सहस्रयोजने वा धन्वानि तन्मसि
नमोऽस्तु रुद्रेभ्यो ये दिवि येषां वर्षमिषवः तेभ्यो दश प्राचीर्दश दक्षिणादश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु तेयं भीष्मो यश्च नो द्वेष्टितमेषां जम्भे दद्मः नमोऽस्तु रुद्रेभ्यो येऽन्तरिक्षे येषां वाद इषवः तेभ्यो दश प्राचीर्दश दक्षिणादश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु तेयं भीष्मो यश्च नो द्वेष्टितमेषां जम्भे दद्मः नमोऽस्तु रुद्रेभ्यो ये पृथिव्यां येषामन्नमिषवः तेभ्यो दश प्राचीर्दश दक्षिणादश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु तेयं भीष्मो यश्च नो द्वेष्टितमेषां जम्भे दद्मः शिवोऽहं रुद्रोऽहम् इति जगद्गुरु स्वरसहित परिष्कर्ता चतुर्वेद ज्ञान ब्रह्मा सिद्धगुरु श्री रमणानंद महर्षि पठिता शुक्ल यजुर्वेदीया षट्षष्टि नमक मंत्र पठ